ராதே கிருஷ்ணா. கந்தம் 1 அத்தியாயம் 9. अथ नवमोऽध्यायः सूत्रोवाच इति भीतप्रजाद्रोगात् सर्वधर्मविवित्सयां ततो विनशनं प्रागाद् यत्र देववृतो बदत् तदा ते भ्रातरः सर्वे तदस्वै स्वर्णभूषितैः अन्वगच्छन् हृदैर्विप्रा व्यासदौम्यादयस्तदा भगवानपि विप्रऋषेरदेन स धनञ्जयः स तैर्व्यरोचत नृपः कुबेरैव गुह्यकैः दृष्ट्वा निबदितं भूमौ दिवसच्युतम् इवामरं प्रणेमो पाण्डवा भीष्मं सानुगासगचक्रिणां तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो दौम्यो भगवान् बादरायणः गृगदस्वो भरद्वाजः सशिष्यो रेणुकासुदः वसिष्ठ इन्द्रभ्रमदः धृतो कृत्समदोषितः कक्षीवान् गौतमोऽद्रिच्च कौशिको सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मराधादयो मदाः शिष्यैरुपेदा जग्मुः कश्यवाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसूतमः पूजयामास धर्मज्ञो देशकालविभागविदे कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययो वातविग्रहं पाण्डुपुत्रान् उपासीनान् प्रसह्य प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैरन्दिभूतेन चक्षुषा अहो कष्टम् अहो न्यायं यद्यूयं धर्मनन्दनाः जीवितुं नार्हतक्लिष्टं विप्रधर्माच्युताश्रयाः संतिदेदिरदे पाण्डौ कृता बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्तातो गवதி मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव गणावलिः यत्र धर्मसुतो राजा गदापाणिर्मृगोदरः कृष्णोऽस्त्रिगाण्डीवं चापं सुहृत्कृष्णस्ततो विपदे न ह्यस्य कर्हिचित् राजन् पुमान् वेदविदित्सितं यद्विजिज्ञासया युक्ता मोक्ष्यन्ति कवयोभिः तस्मादिदं दैवतन्त्रं यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढचरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षीनारदः साक्षात् भगवान् कपिलो नृभ यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरो सचिवं दूतं सौहृदादद सारथिं सर्वात्मनः समदृशो ह्यद्वयस्य नहङ्कृतेः तत्कृतं मदिवैषम्यं निरवध्यस्य न क्वचित् तदापि एकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे असून्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् यदिन् कळेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कळेवरं यावदिदं ह्यनोम्यहं प्रसन्नः सारुणलोचनोल्लसन् मुगाम्बुजो ध्यानपदच्चतुर्भुजः सूदोवाच युधिष्ठिरस्तदा कर्ण्य शयानं सरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां च अनुशृण्वतां पुरुषस्वभावविहितान् यदा वर्णं यदाश्रमं वैराग्यरागोपादिभ्याम् आम्नादोपाय लक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समास व्यासयोगतः धर्मार्थकाममोक्षाञ्च सगोपायान् यदा मुनि नानाख्यानेदिहासेषु वर्णयामास तत्त्वविदे धर्मं प्रवदतस्तस्य स कालप्रत्युपस्थितः यो योगिन चन्दमृत्योः वाञ्छितस्तु उत्तरायणः तपोवसंहृत्य गिरः सकर्षणीः विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीडपडे चतुर्भुजे पुरस्थिते मीलितधारयते विशुद्धया धारणया हदा शुभः तदीक्षये वासु गदायुधव्यदः निवृत्त सर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसजन् जनार्दनम् श्रीभीष्मोवाच इति मदिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्ने ससुगमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं ददाने वपुरलघकुलावृदाननाब्जं विजयसखेरधिरस्तु मे नवद्या युधि दुरगरजो विधूम्र विश्वके कचलुलित समवार्यलङ्कृतास्ये
मम निशितशरैर्विविद्यमानत्वची विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरदन्निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृदवति पार्थ सखेरतिर्ममास्तु व्यवहितपृतनामुकन्निरीक्ष्य स्वजनवदादिमुखस्य दोषबुद्ध्या कुमतिमकरदात्मविद्यया यच्चरणरदि परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा सुधमधिकर्तुमवप्लुतोरदस्तः धृतरथचरणोऽभ्ययाच्चलद्गुः हरिरिव हन्तुमिवं गदोत्तरीयः स्थितविशिखहतो विशीर्णदंसक क्षतज परिप्लुत आततायिनो मे प्रसभमविससारमद्वदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथ कुटुम्ब आत्ततोत्रे धृतहयरस्मिनितश्रीक्षणीये भगवतिरतिरस्तु मे मुमुक्षोर्यमिग निरीक्ष्य हदा गता सरुत्वम् ललितगतिविलासवल्कुहास प्रणय निरीक्षण कल्पितोरुमानाः कृतमनुकृतवद्य उन्मदान्ताः कृतिमगन् किल यस्य को भवत्वः मुनिवननुभवर्य सङ्कुलेऽन्त सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा तमिमहं शरीरभाजां हृदि हृदि दिष्टितमात्मकल्पितानां प्रतिदृशमिव नैगधार्गं येगं समधिगतोऽस्मि विदूरभेदमोहः सुधोवाच कृष्ण एवं भगवती मनोवाक्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सुन्दश्वास उपारमते सम्पद्यमानमाज्ञाये भीष्मं ब्रह्मणि निष्कले सर्वे बभुवुस्ते तूष्णीं वयां सेवदिनाद्यये तत्र दुन्दुभयोनेतुः देवमानववादिताः ससंसुसादवो राज्ञां कात्पेदो पुष्पवृष्टैः तस्य निर्करणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुभुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः तदस्ते कृष्णहृदयाः स्वाश्रमान् प्रयुः पुनः ततो युधिष्ठिरो गत्वा सखः कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः श्रीहरये नमः गोपिका देवनस्मरणं गोविन्द गोविन्द